पूर्वे साध्याः सन्ति देवाः स्वाहा अद्भ्यः संभयिताः परेतिभियैरासा च विषवकर्मणाः समवर्तताग्रे तदयतवष्टाभ्येदा तदरूपामेति तन्नमर्त्यस्य देवतवामाजानामगरे स्वाहा वेदाहमेतं पुरुखं महन्तमादित्यवर्णन्तमसः परस्तात् तामेव वेदनवाति मृत्यो मे दीनान्याः पन्था प्रदीयते अनाय स्वाहा पराजावतिश्चाराति गर्भे अन्तराजायमानो बहुधा प्रजायते तस्या योनिं परिपश्यन्ति धीरास्तथमिन् हातस्थुर्भुवनानि विषवा स्वाहा ज्योतिर्वेभ्य आतपति जो देवानां पुरोहितः पूर्वजो देवेभ्यो जातो नमो रुद्राय ब्रह्मये स्वाहा रुजं ब्रह्मं जनयन्तु देवा अग्रे तद्भरुवन्ना जतवैवं ब्रह्मणो विद्यात् तस्या देवा आसन्नवासे स्वाहा श्रीष्ठाते लक्ष्मीश्च पत्न्या बाहुरात्रे पार्श्वे नक्षत्राणि रूपमशविनो वियातम् ईखाणामुम्म ईखाणा सर्वलोकम् ईखाणा